वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां सर्वासां च कृते स्वागतं सुस्वागतं च व्याहरामि। इदं त्रयोदशपत्रं पाठ्यग्रन्थः भवति लघुशब्देन्दुशेखरः कारकप्रकरणस्य कर्तृकर्मणः कृति इति सूत्रम् आधृत्य विचारः क्रियते। अधुना आदौ पाठस्य मुख्यांशाः एवं भवन्ति। अत्र सूत्रे शेषे इति पदं नानुवर्तते। स्तोकं पाकः इत्यत्र षष्ट्यभावः, क्रियाविशेषणानां समासाभावः। सूत्रे कृद्ग्रहणं किमर्थम् इति शङ्का। अत्र समाधानं तण्डुलानां पाचकतरः इत्यस्य षष्टिविभक्तिः कृतपूर्विकटं वाक्यस्य साधुत्वविधानम्। आदौ उपक्रमः प्रस्तूयते। षष्टिविभक्तेः चत्वारः भेदाः परिकल्पिताः शास्त्रे। तद् यथा शेषे षष्ठी, प्रतिपदविधाना षष्ठी, कारकषष्ठी, उपपदषष्ठी च। षष्टिशेषे इति सूत्रेण या षष्ठी विभक्तिः विधीयते सा शेषे षष्ठी इति उच्यते। शेषे षष्ठी इत्येव सिद्धे पुनः प्रतिपदम् अष्टाभिः सूत्रैः षष्टिविधानं पाणिनिना कृतम्। एषा षष्ठी भवति प्रतिपदविधाना षष्ठी। अस्याः प्रयोजनं प्रतिपदविधाना षष्ठी न समस्यते इति वार्तिकेन समासो निषेधः। शेषषष्ठी विषये प्रतिपदविधाना षष्ठी विषये च अस्माभिः चर्चा कृता। कृज्जु शब्द उपादानेन तु या षष्ठी विहिता सैव कृज्योगा कथ्यते। सा कारकषष्ठी पदेन अभिधीयते। या च विभक्तिः क्रियामाश्रित्य उत्पद्यते सा कारकविभक्तिः। एतादृशी षष्टिविभक्तिरपि कारकषष्टित्वेन गृह्यते। यथा दिवस्तदर्थस्य इति सूत्रेण विहिता षष्टिविभक्तिः। अत्र कर्मत्व प्रकारकः एव बोधः भवति, न तु सम्बन्धबोधः। कारकषष्ठी विधायकानि दशसूत्राणि पाणिनिना प्रणीतानि। कर्तृकर्मणः कृतिसूत्रेण या षष्ठी विधीयते सा तु कारकविभक्तिः। अधुना सूत्रार्थः विविच्यते। कर्ता च कर्म च कर्तृकर्मणि तयोः कर्तृकर्मणोः। कर्तृकर्मणोः इति षष्ट्यन्तं पदं, कृति इति सप्तम्यन्तं पदं, द्विपदम् इदं सूत्रम्। अनविहिते इति सूत्रस्य अधिकारो वर्तते। यत्र प्रत्ययग्रहणे यस्मात् सविहितः तदन्तस्य ग्रहणम् इति परिभाषया तदन्तग्रहणे कृदन्तार्थः गम्यते। तथा च कृत्प्रत्ययान्त शब्दस्य योगे अनविहिते कर्तरि कर्मणि च षष्ठी स्यात् इति सूत्रार्थः संपद्यते। इदं विधिसूत्रम्। अनेन सूत्रेण षष्ठी विभक्तिः विधीयते। कृति इति सप्तम्यन्तं पदम्। अत्र कस्मिन् अर्थे सप्तमी इति जिज्ञासायां कृति इति सति सप्तमी इति शास्त्रकारेण प्रतिपादितं। तद्विषये अधुना विचारः करिष्यते। सूत्रे
कृतिपदम सप्तम्यंतम अत्र न औपश्लेषिक सप्तमी। यदि औपश्लेषिकाधिकरणे सप्तमी स्यात् तदा तस्मिन्नीति निर्दिष्टे पूर्वस्य इति परिभाषायाः प्रवृत्तिः स्यात्। एवंच कृदन्तपदयोगे अव्यवहितस्य पूर्वस्य कर्तुः कर्मणः च षष्ठी स्यात् इति सूत्रार्थः स्यात्। तेन कृतिः कृष्णस्य इत्यत्र षष्ठी न प्राप्नोति। यतः कृदन्तात् परस्य कर्तुः कृष्णस्य उपस्थितिः वर्तते। एवंच जगतः कर्ता कृष्णः इत्यत्र व्यवहिते जगत रूपे कर्मणि षष्ठी न स्यात्। यतोहि औपश्लेषिक अधिकरणे तस्मिन्नीति निर्दिष्टे पूर्वस्य इति परिभाषायाः प्रवृत्तौ अव्यवहितस्य अर्थः आगच्छति। अत्र कृतिः कृष्णस्य इति वाक्ये अव्यवहिते पूर्वे षष्ट्यन्तं पदं न वर्तते। कृतिः इति कृदन्तपदं तस्मात् परम कृष्णस्य इति वर्तते, अतएव षष्ठी न प्राप्नोति। तथैव जगतः कर्ता कृष्ण इत्यत्र व्यवहिते जगत रूपे कर्मणि षष्ठी अपि न भवति। अतएव अतः कृति इत्यत्र सति सप्तमी इति नागेशेन प्रतिपादितम्। तथा च कृति सति प्रत्यासत्या कर्तृकर्मणोः षष्ठी इत्यर्थः लभ्यते। अत्र शेषे इति पदम् अनुवर्तते न वा इति प्रश्नः आगच्छति। षष्ठी शेषे इति सूत्रात् शेषे पदं नानुवर्तते इति नागेशेन उक्तं, तद्विषये चर्चा क्रियते। षष्ठी शेषे इति सूत्रात् अत्र शेषे इति नानुवर्तते। यदि शेषे इति संबध्यते तदा कर्तृकर्मणः कृति इति सूत्रं व्यर्थं स्यात्। यतोहि शेषत्वविवक्षायां षष्ठी शेषे इति सूत्रेणैव षष्ठीविधानं संभवति। यथा षष्ठी शेषे इति सूत्रेण एव कार्ये सिद्धे समासवारणाय अष्टसूत्राणि पाणिनिना विरचितानि, तथैव अत्रापि समास निषेधाय कर्तृकर्मणः कृति इति सूत्रं विरचितम् इति वक्तुं न शक्यते। यतः कृज्योगा षष्ठी समस्यते इति समास विधानम इष्टम। अर्थात यदि शेषे इति पदम अनुवर्तते तदा षष्ठी शेषे इति सूत्रस्य यद कार्यं कर्तृकर्मणोः कृति इति सूत्रस्य तदपि कार्यं स्यात्। उभयत्र समास विधानं भवति, षष्ठी अपि विधीयते। अतएव कर्तृकर्मणोः कृति इति सूत्रं व्यर्थं स्यात्। अतएव अत्र शेषे इति पदं नानुवर्तते। एवं शेषपदस्य अनुवर्तनाभावे वाक्यस्य अर्थबोधः अपि भिन्नः भवति। यथा कृष्णस्य कृतिः इत्यत्र यदि शेषपदम् अनुवर्तेत तर्हि तत्र कृष्णस्य कृति इति वाक्ये कृष्ण संबंधी कृति इति अर्थः स्यात्। किन्तु शेषपदस्य अनुवर्तनाभावे कृष्णस्य इति या षष्ठी तस्याः षष्ठेः अर्थः भवति कर्ता, ङस् विभक्तेः अर्थः भवति कर्ता। अतएव कृष्ण कर्तृका सृष्टिः इति अर्थः स्यात्, कृष्ण कर्तृका कृतिः इति अर्थः स्यात्। अतएव
शेषपदं नानुवर्तते इति सिद्धान्तः। अधुना सूत्रस्य उदाहरणं प्रस्तूयते। कर्तरिषष्ट्याः उदाहरणं कृष्णस्य कृतेः करणं कृतेः स्त्रियां भावे तिन् प्रत्ययः भवति। उत्पत्ति अनुकूल व्यापारः क्रुधातोः अर्थः। एतादृश व्यापारस्य जनकः कृष्णः भवति अत्र कर्ता। अतः कर्तृवाचकात् कृष्ण शब्दात् षष्ठी विभक्ति विधीयते, यतो हि कृतिः इति कृदन्तपदं वर्तते। कर्मषष्ट्याः उदाहरणं भवति। जगतः कर्ता कृष्णः। क्रुधातोः त्रिस्प्रत्यये कर्ता इति रूपं निष्पन्नं। कृदन्तपदमिदं त्रिस्प्रत्ययेन कर्तुः उक्तत्वात् कृष्णपदात् फलाश्रयत्वात् जगतः कर्मत्वात् तद्वाचकात् षष्ठी भवति। अतः जगतः इति षष्ट्यन्तं पदं सिद्ध्यति। स्तोकं पाकः इत्यत्र कथं षष्ठी न स्यात् इति शंका उदेति। स्तोकं पाकः इत्यत्र स्तोकं भवति क्रियाविशेषणं। क्रियाविशेषणानां कर्मत्वम् एकत्वं क्लिबत्वं च इति नियमो अस्ति। अनेन क्रियाविशेषणानां कर्मत्वात् स्तोकपदस्य कर्मत्वं सिद्धं भवति। पच धातोः घञ् प्रत्यये पाकः इति रूपं निष्पन्नम्। इदं च कृदन्तपदम्। अतः पाकः इति कृदन्तपदयोगे कर्मवाचकात् स्तोकपदात् षष्ठी स्यात् इति शंका उदेति। अत्र समाधानं क्रियते। कर्ता धात्वर्थे भेद संबंधेन अन्वेति। एवं च अनेन सूत्रेण अनुक्ते कर्तरि षष्ठी विधीयते। सूत्रे कर्तृपद साहचर्यात् कर्मणः यदा धात्वर्थे भेद संबंधेन अन्वयो भवति तदा अनुक्ते कर्मणि षष्ठी स्वीक्रियते। अतः स्तोकं पाकः इत्यत्र षष्ठी न भवति, यतो हि स्तोकं पाकः इत्यत्र अभेदान्वयो भवति। स्तोका भिन्ना या विक्लितिः तदनुकूल व्यापारः। अर्थात स्तोकं पाकः इत्यत्र भेद संबंधेन अन्वयाभावात् षष्ठी न भवति। एवं च क्रियाविशेषणानां सर्वत्र अभेदेन अन्वय भवति। व्युत्पत्तिवादेपि स्तोकं पाचकः स्तोकं पाकः इत्यत्र अभेदान्वय विचारः तत्र कृतः। अतएव यत्र कर्मणः भेदेन अन्वय भवति तदा कर्तृकर्मणः कृति इति सूत्रेण षष्ठी विधीयते। यत्र अभेदान्वय भवति तत्र अनेन सूत्रेण षष्ठी न भवति इति सिद्धान्तः। अतएव स्तोकं पाकः इत्यत्र अभेदेन अन्वयात् एव षष्ठी वार्यते। अधुना क्रियाविशेषणानां समास अभावः इति विषये विचारः प्रस्तूयते। क्रियाविशेषणस्तोक दारुणादिभ्यः कर्तृकर्मणः कृति इति सूत्रेण षष्ठी न भवति। न केवलं षष्ठी अपितु समासोऽपि न स्यात्। स्तोकं पाचकः इत्यादौ विशेषणं विशेष्येण बहुलम् इति सूत्रेण कर्मधारय समासोऽपि अत्र न प्राप्नोति। अत्र पाचक इति विशेष्यवाचकपदेन साकं स्तोकरूप विशेषणस्य अन्वयो न वर्तते। स्तोकस्य
क्रिया विशेषणत्वात् पाचक एक देश पच धात्वर्थ एव स्तोक पदस्य अन्वय भवति। समुदायेन पाचक इति पदेन अन्वयः न भवति। अतएव अत्र सामर्थ्यं नास्ति। सामर्थ्यभावात् समर्थ पदविधि इति नियमेन अत्र समासोऽपि न भविष्यति। यदि कर्मधारय समास न भवति मास्तु, किंतु सहसुपासूत्रेण समास भवतु नास्ति। एवं च सहसुपासूत्रेणापि सुप्सुपा समासो न प्राप्नोति। जतो हि अनेन सूत्रेण सुबन्तेन साकं सुबन्तस्य समासो भवति। अत्र स्तोकम् इति सुबन्तं पदं, पाचकः इति सुबन्तं पदं, किन्तु पाचक समुदाये स्तोकस्य अन्वयाभावात् सामर्थ्यं नास्ति। सामर्थ्याभावात् सहसुपासूत्रेणापि सुप्सुपा समासो न भविष्यति। कृष्टः श्रितः इत्यत्र कथं पदैकदेशे अन्वये समासो भवति इति शंका। पदार्थस्य पदार्थेन साकम् अन्वय स्वीकारे सामर्थ्यस्य उपपत्ति भवति। एवं च सामर्थ्ये सति समासः भवति। अतः कृष्णं श्रितः इत्यत्र समासो न स्यात्। यतः कृष्ण पदार्थस्य श्रित पदार्थैकदेशे तत्र क्रियायाः एकदेशे अन्वय स्वीकारात् समुदाय क्रियान्वय भावात् सामर्थ्यं नास्ति। अतः श्रितादि पद घटक श्रीधात्वर्थ द्वारके सामर्थ्ये कथं प्रवृत्ति भवति इति शंका आगच्छति। अत्र समाधानं क्रियते। यदि सामर्थ्याभावात् कृष्णं श्रितः इत्यादौ समासो न स्यात्, तदा द्वितीयाश्रितातीतपतीतगतात्यस्तप्राप्तापन्नैः इति सूत्रं व्यर्थं स्यात्। अतः सूत्रारंभ सामर्थ्यात् अवयवद्वारके सामर्थ्ये समासस्य प्रवृत्तिर्भवति। नागे समते तु विशिष्टे श्रितशब्दे कर्म निरूपकत्वम् आरोप्यते। अतः कृष्णं श्रितः इत्यत्र समासो भवत्येव। विशेषणं विशेष्येन बहुलम् इति सूत्रं तु नीलोत्पलम् इत्यादौ चरितार्थम्। अतः सामर्थ्ये एव विशेषण समासः कल्पनीयः। पदार्थस्य पदार्थैकदेशे अन्वये सामर्थ्याभावात् दारुणं यथा भवति तथा अध्यापकः इति अर्थे दारुणाध्यापकः इत्यत्र समासाभावः दर्शितः पतंजलिना महाभाष्ये। अतएव वार्तिककृता कात्यायनेन मलोपवचनम् इति वार्तिकं रचितम्। धात्वर्थे समासाभावात् एव पूजनात् पूजितम् इति सूत्रे भाष्ये दारुणाध्यापक इत्यस्य सिद्ध्यर्थं मलोपवक्तव्यम् इति वार्तिकं प्रारब्धम्। यदि समासः स्यात् तर्हि सुपधातु प्रातिपदिकयोः इति सूत्रेण सुप्लुकि दारुणाध्यापकः इति रूपं निष्पन्नं स्यात्। तदर्थं मलोपवचनस्य आवश्यकता नास्ति। यदि वाक्ये एव मलोपार्थं तद्वचनम् आवश्यकं तर्हि वाक्ये मलोपश्च वक्तव्यः इति वदेत्। वार्तिकस्य स्वरूपं वाक्ये मलोपश्च वक्तव्यः इति स्यात्। वाक्ये मलोपस्य
अनिष्टत्वातेव कयटेन उक्तं यत् क्रियाविशेषणं दारुणादयः इत्यत्र वयधिकरण्यात् समासो न प्राप्नोति। वयधिकरण्यात् नाम एकार्थी भाव सामर्थ्य अभावात् समासो न प्राप्नोति, अतः मलोप विधीयते। सुप्सुपा समासस्य असार्वत्रिकत्वात् न ग्रहणीयम् इत्यपि कयटेन उक्तम्। सूत्रे कृद्ग्रहणं किमर्थम् इति शंका। धात्वर्थ व्यापाराश्रयस्य कर्तृसंज्ञा भवति। धात्वर्थ व्यापारजन्य फलाश्रयस्य कर्मसंज्ञा भवति। अतः कर्तृकर्म पदाभ्यां क्रिया आक्षिप्यते। क्रियावाची तो धातुरेव। एवंच कारकान्वय योग्यता वच्छेदक रूपेण साध्यत्वेन धातुभिरेव क्रियायाः उपस्थितिर्भवति। केवल धातोः प्रयोग न भवति, न केवल प्रकृतिः प्रयोक्तव्या इति वचनं वर्तते। धातोः प्रत्ययद्वयं भवति। तिङ् प्रत्ययाः कृत् प्रत्ययाश्च। तत्र तिङ् प्रत्यय योगे षष्ठी विभक्तिः न भवति, यतोहि न लोकावयनिष्ठा खलर्थतृणामिति सूत्रेण षष्ठी निषिध्यते। तथा च कृदेव अवशिष्यते। अतः स्वतः कृदन्त तदादि योगे एव कर्तृवाचकात् कर्मवाचकात् च षष्ठी भविष्यति। अतएव पुनः सूत्रे कृद्ग्रहणं किमर्थम् इति लिखितस्य प्रश्नस्य आशयः। अत्र समाधानं क्रियते। सतेन कृतः सत्यः अश्वः अभ्रिया काष्ठकुद्दालेन यः खनति सः अभ्रिकः। अत्र तद्धितान्त पदे क्रिया वर्तते। सत्यः अश्वः इत्यत्र क्रयण क्रियास्ति, आभृकः इत्यत्र खनन क्रिया विद्यते। अतः अत्र षष्ठी स्यात्। षष्ठी वारणाय कृद्ग्रहणम् आवश्यकम्। एवंच अध्यारीढम् इति अर्थे अधिकम् इति सूत्रेण अधिक शब्दः निष्पन्नः। आरोहण क्रियायाम् अन्मीतत्वात् अधिका खारी द्रोणेन इति वाक्ये द्रोणे कर्तरी तृतीया भवति। यदि धातुतः उपस्थितिर्भवति तर्हि द्रोणे कर्तरी षष्ठी स्यात्। अत्रापि षष्ठी वारणाय कृद्ग्रहणम् आवश्यकम्। वस्तुतः एतन्न कृद्ग्रहणस्य प्रयोजनम्। किमर्थम् इति विचारः क्रियते। सत्यः अश्वः आभृकः इत्यादौ तद्धितान्तात् पदात् कारकान्वययोग्यतावच्छेदक रूपेण साध्यत्वेन क्रियायाः उपस्थितिः न भवति। अतः अत्र कारकाणाम् अन्वयो न स्यात्। अत्रार्थे भाष्यमेव प्रमाणम्। अतएव हिरुक् इत्यादौ वर्जन क्रिया उपस्थितावपि साध्यत्वेन ततो अनुपस्थितेः हिरुक्पद योगे कर्मादि संज्ञा न विधीयते। अतः षष्ठी न प्राप्नोति। तेन देवदत्तेन सत्यः अश्वः इत्यादौ षष्ठी वारणं न कृद्ग्रहणस्य प्रयोजनम्। एतेन अन्येषां मतं
खंडितम अधिका खारी द्रोणेन इत्यत्रापि कृद्ग्रहणस्य प्रयोजनं नास्ति। अत्र वाक्ये द्रोणपदे कर्तरि तृतीया न भवति, तर्हि कस्मिन् अर्थे तृतीया? अत्र तु हेतौ तृतीया। तत्र द्रोणपदेन जनकत्व रूप हेतुत्व सत्वात् हेतौ इति सूत्रेण तृतीया भवति। अतः अत्रापि षष्ठी न प्राप्नोति। सूत्रे कृद्ग्रहणम् उत्तरार्थम् इति विचारः प्रस्तूयते। यद्यपि कर्तृकर्मणः कृति इति सूत्रे कृद्ग्रहणस्य प्रयोजनं नास्ति, तथापि उत्तरसूत्रार्थं कृद्ग्रहणम् आवश्यकम्। यथा न लोकाव्ययनिष्ठा खलर्थतॄणाम् इत्यत्र कृद्ग्रहणम् आवश्यकम्। कृत्पदस्य अनुवर्तनेन अव्ययपदेन कृद्ग्रहणम् इत्यर्थः स्यात्। कृद् अव्ययस्य एव योगे षष्ठी निषिध्यते, अन्य अव्ययस्य योगे षष्ठी भवत्येव। अतएव गृहस्य उपरि इत्यादौ नाशौ निषेधः, अतएव षष्ठी भवत्येव। एवं च उभयप्राप्तौ कर्मणि इत्यत्र उभयप्राप्ति इति पदे बहुब्रीहि समास विधानाय कृद्ग्रहणम् आवश्यकम्। यदि कृत्पदस्य अनुवृत्तिः न स्यात् तर्हि उभयोः कर्तृकर्मणोः षष्ट्योः प्राप्तिः यस्मिन् कृति इति बहुब्रीहि समासो न स्यात्। अतः कृद्ग्रहणं कर्तव्यमेव। वस्तुतः एतदपि न कृद्ग्रहणस्य प्रयोजनम्। एतद्विषये चर्चा क्रियते अधुना। न लोकाव्ययनिष्ठा खलर्थतॄणाम् इति सूत्रे कृद्ग्रहणस्य आवश्यकता नास्ति। यतोहि अव्ययार्थस्य ये कर्तृकर्मणि इति व्याख्यानेन इष्टसिद्धिर्जायते। कृद् अव्ययस्थले एव अव्ययार्थस्य ये कर्तृकर्मणि इति संभवतः तयोः कर्तृकर्मणोः क्रियायोगे एव संभवात्। उभयप्राप्तौ इत्यत्र बहुव्रीहि समास विधानाय अपि कृद्ग्रहणं नावश्यकम्। एकाच द्वे इति सूत्रे एकाच पदे बहुब्रीहि समासो विहितः। अत्र अन्य पदार्थ भवति धातुः। अन्य पदार्थस्य धातुपदस्य श्रवण अभावेपि एको वच् यस्मिनिति सामान्यतः एव यत्किंचित् विशेष्यम् आदाय बहुब्रीहि भवति, व्याख्यानात् सिद्धेर्भवति। अतएव अत्रापि बहुब्रीहि समासः भवत्येव कृत्पदस्य अभावे। उभयप्राप्त इत्यत्रापि शब्दात् कृतिपदस्य अनुपस्थितत्वेपि बहुब्रीहि समास विधाने न कोऽपि दोषः। गुणभूते निष्कर्तरि षष्ठी विधानं कृद्ग्रहणस्य प्रयोजनम् इति विविच्यते। भेदिका देवदत्तस्य यज्ञदत्तस्य च कष्टनाम इत्यादौ गुणभूते नीच प्रकृत्यर्थकर्तरि षष्ठी विधानाय कृद्ग्रहणम् आवश्यकम्। अर्थात भेदनम भेदिका निजंतात् पर्याय अर्हण इति
भावे णमुच प्रत्यय अथवा धात्वर्थ निर्देशे नवुट। प्रधान अप्रधानयोः प्रधानस्य ग्रहणमिति न्यायेन प्रधाने देवदत्ते निजन्तकर्तरि कृज्योगे षष्ठी भवति। अप्रधाने गुणभूते प्रयोज्ये कर्तरि यज्ञदत्ते षष्ठी विभक्ति ही न प्राप्नोति। अतः प्रयोज्य कर्तरि षष्ठी विधानार्थम कृतपदम यौगिकम इति स्वीकृतम एवं च करोति इति कृत इति कर्तृपदम एवं व्याख्यानेन गौणे कर्तरिणिच कर्तरि अपि षष्ठी भविष्यति। अतएव कृद्ग्रहणम आवश्यकम। वस्तुतः एतदपि न कृद्ग्रहणस्य प्रयोजनम्। अत्र यत्नं विना षष्ठी सिद्ध्यति। यथा चैत्रेण मैत्रेण ओदनः पच्यते इति वाक्ये अप्रधाने प्रयोज्य कर्तरि मैत्रे तृतीया विधीयते विनैव यत्नं तथैव यत्नं विनापि अप्रधाने कर्तरि यज्ञदत्ते षष्ठी भविष्यति। एतदर्थं कृद्ग्रहणं न कर्तव्यम्। एतत् सर्वं मनसि निधाय दीक्षितेन सिद्धान्तकौमुद्यां वृत्तौ अतः कृति किम् इति प्रश्नः उत्थापितः। एतदेव कृति किम् इति प्रश्नस्य आशयः। कृति किम् इति प्रश्नम् उत्थाप्य तदिते माभूत् इति उत्तरितं दीक्षितेन। अर्थात तदितांत शक्ति ग्रहमात्र प्रयोज्य उपस्थिति विषय क्रियायाः कर्तरि कर्मणि च षष्ठी माभूत् इत्यर्थः। सूत्रे कृद्ग्रहणेन कृदंत पर्याप्त अनुभाविक शक्ति ग्रह प्रयोज्य शाब्दबोध विषय क्रिया निरूपित कर्तृकर्मणोः षष्ठीति सूत्रार्थ। उदाहरणं यथा कृतपूर्वी कटम् इति। नेक्स्ट कृतः कटः पूर्वम् अनेन इति विग्रहे सकर्मकात् क्रीधातोः अक्त प्रत्यये पूर्वपदेन साकं समासो न भवति। अतः पूर्वं कृतम् अनेन इति विग्रहं कृत्वा कटरूपकर्मणः अविवक्षा क्रियते। एवं च अकर्मकत्वात् पूर्वं भावे अक्त प्रत्यये कृत इति रूपं निषिद्धम्। ततः पूर्व शब्देन समासे सपूर्वाच्च इति सूत्रेण इनि प्रत्यये कृतपूर्वेति प्रयोगः सिद्ध्यति। ततः कटकर्मणः विवक्षायां कृतपूर्वी कटम् इति भवति। अत्र तदितान्तेन कृतपूर्वी पदेन करणक्रियायाः उपस्थितत्वात् कटपदात् न षष्ठी स्यात्। तण्डुलानां पाचकतरः इत्यत्र कथं षष्ठी इति शंका गच्छति। यदि तदितान्तेन कृतपूर्वी पदेन क्रयणक्रियायाः उपस्थितत्वात् अनेन सूत्रेण षष्ठी न भवति तदा तण्डुलानां पाचकतरः इत्यत्र तण्डुलपदात् कथं षष्ठी स्यात् इति शंका। पाचकतरः इति तदितान्तं पदं पाचक इति कृदन्तपदशब्दात् तद्धितः तर प्रत्ययो भवति। अत्र समाधानं क्रियते। तण्डुलानां पाचकतरः इत्यत्र तरप्रहितस्य पाचकशब्दस्य स्वतन्त्ररूपेण प्रयोगः भवति। अतः कृदन्तपदेन
पाचकपदेन क्रियायाः उपस्थितिर्भवति एवंच तस्याः क्रियायाः कर्म भवति तण्डुलपदम् अतः कर्तृकर्मणोः कृते इति सूत्रेण षष्ठी भवत्येव। अतएव सिद्धान्तकौमुद्याम् उक्तं तद्धिते मा भूतिति न तु तद्धिताधिक्ये मा भूतिति उक्तम्। एवंच भाष्येपि तद्धितस्य ये कर्तृकर्मणि तत्र मा भूत् कृतो ये कर्तृकर्मणि तत्रैव यथा स्यात् इति उक्तम्। कृतपूर्विकटम् इत्यत्र वाक्यम् अशुद्धम् इति शंका। कृतः कटः पूर्वम् इति विग्रहे कृतक्रियायाः कर्म भवति कटपदम्। काः कृतः इति प्रश्ने कटः इति उत्तरम् आयाति। कृतपदार्थस्य कटपदार्थसापेक्षत्वेन सापेक्ष्यम् असमर्थवत् भवति इति वचनेन एकार्थीभावरूपसामर्थ्याभावात् कृतपदेन साकं पूर्वपदस्य समासो न प्राप्नोति। एवंच सपूर्वाच्च इनि प्रत्ययोपि न भवति। अतः कृतपूर्वीकटम् इति वाक्यमेव शुद्धम् इति शंका। अत्र समाधानं क्रियते। क्रीधातोः भावयुक्त प्रत्ययो विहितः। अत्र कर्मणः विवक्षा न कृता। ततः कृतपदस्य पूर्वपदेन सह समासो भवति। समासात् पूर्वं कर्मान्वयाभावात् कृतपदस्य सापेक्षत्वं नास्ति। अतः एकार्थीभाव सामर्थ्यस्य सत्वात् समासो भवति। अतएव अधीति व्याकरण इत्यत्र अक्तस्य इनि विषयस्य कर्मणि उपसंख्यानम् इति वार्तिकेन कर्मवाचकात् व्याकरण शब्दात् सप्तमी सिद्ध्यति। अत्र अधिपूर्वकात् इंग अध्ययने इति धातोः भावेयुक्त प्रत्यये अधितम् इति पदं निष्पन्नम्। ततः इनि प्रत्यये अधीति इति रूपम्। व्याकरणम् अधीतवान् इति अर्थे अधीति व्याकरणे इति प्रयोग भवति। अत्र इन्यर्थं प्रति गुणभूतावध्ययन क्रिया प्रयोज्या कर्म संज्ञा। भाष्येऽपि उक्तं यत् यदा वाक्यं न तदा भावेयुक्त प्रत्ययः। यदा भावे प्रत्ययो विहितः तदा कटकर्मणः विवक्षा न भवति। एवं च समासो भवति। स च समासो न कर्मक्त प्रत्ययान्तेन भवति अपितु भावक्रान्तेन सह। यमेव कर्मणः अविवक्षा नाम अर्थात प्रयोगानुरोधिनी विवक्षा भवति। पूर्वं कटकर्मणः अविवक्षा समास तद्धित विधान अनन्तरं कर्मणः कटस्य विवक्षा। अतः अत्र भाष्यमेव प्रमाणम्। एतादृशस्य केवलस्य क्वापि अप्रयोगेण तद्धितान्त समुदाय शक्त्या क्रिया उपस्थापकत्वेन तद्योगे कटशब्दात् षष्ठी न भवति। एवं च अनुक्ते कर्मणि द्वितीया इति द्वितीया भवति। अतः कटम् इत्यत्र द्वितीया विभक्तिः। कृतपूर्वी इत्यत्र भावयुक्त प्रत्यय विधानं व्यर्थम् इति शंका। क्रीधातोः नपुंसके भावे अक्तः इति सूत्रेण अक्त प्रत्यये कृतम् इति रूपं निष्पन्नं भवति। सकर्मक धातोः नपुंसके भावे अक्त प्रत्ययो विधीयते। अतः
कर्मणः अविवक्षां विधाय भावे अक्त प्रत्यय विधान प्रयासो व्यर्थः इति शंका। अत्र समाधानम् उपस्थाप्यते। वस्तुतः नपुंसके भावे अक्तः इति सूत्रेण अकर्मक धातोरेव अक्त प्रत्यय विधीयते, न तु सकर्मक धातुः अक्त प्रत्ययः। अत्र अकर्मकेभ्यः इति पदस्य अनुवर्तनं भवति। अकर्मक पदानुवृत्तौ भाष्यमेव प्रमाणम्। ददेहि दुःखस्य मादृग्भ्यो ध्यायेयामोदमुत्तमम् इत्यत्र आमोदस्य कथं न षष्ठी इति शंका। ददेहि दुःखस्य मादृग्भ्यो ध्यायेयामोदमुत्तमम् इति भट्टिकाव्यस्य पद्ये आमोदम् इति कर्मवाचकं पदम्। अत्र ददेहि ध्यायेहि इति कृदन्तपदं वर्तते। कृदन्तपदयोगे कर्तृकर्मणोः कृते इति सूत्रेण षष्ठी प्राप्नोति। अतः षष्ठी विभक्तेः प्रयोगः कथं न कृतः दण्डिना इति शंका आगच्छति। अत्र समाधानं क्रियते। अत्र पद्ये गृहीत्वा इति पदस्य अध्याहारः कर्तव्यः। पुष्पादीनाम् आमोदं गृहीत्वा दुःखैः ददेहि एतादृशः अन्वयो विधेय। अतः आमोदम् इति गृहीत्वा इत्यस्य कर्मत्वात् द्वितीया भवति, न तु षष्ठी। अत्रापि कर्तृकर्मणः कृते इति सूत्रेण षष्ठी प्राप्ता, परन्तु न लोकाव्ययनिष्ठा इति सूत्रेण कृदन्तव्यययोगे षष्ठी निषेधात् द्वितीया विहिता। एवं प्रकारेण कर्तृकर्मणोः कृते इति सूत्रस्य व्याख्यानं सम्पन्नम्। अधुना पाठ्यस्य मुख्यः अंशः उपस्थाप्यन्ते। कर्तृकर्मणः कृते इति विधिसूत्रम्। अनेन सूत्रेण षष्ठी विभक्तिर्भवति। इयं कृज्योगलक्षणा षष्ठी इति उच्यते। चतुर्विधेषु षष्ठीषु यं कारकषष्ठी। कृज्योगे कर्तरि कर्मणि च षष्ठी स्यात् इति सूत्रार्थः। कृज्योगा षष्ठी समस्यते। षष्ठी शेषे इति सूत्रात् शेषपदम् अत्र नानुवर्तते। कृति इत्यत्र सति सप्तमी न तु औपश्लेषिक सप्तमी। स्तोकं पाकः इत्यत्र क्रियाविशेषणत्वात् कर्मवाचकात् स्तोकपदात् षष्ठी न भवति। स्तोकं पाचकः इत्यादौ क्रियाविशेषणपदेन साकं समासोऽपि न भवति। तद्धितान्तपदयोगे षष्ठीवारणाय सूत्रे कृद्ग्रहणं विहितम्। तण्डुलानां पाचकतरः इत्यादौ कृदन्तप्रयोगस्य पृथक् उपस्थितित्वात् तद्धितयोगेऽपि षष्ठी न भवति। सूत्रे कृद्ग्रहणात् कृतपूर्विकटम् इत्यत्र कटपदात् न षष्ठी। अत्र क्रीधातोः भावे अक्तप्रत्ययो विहितः, कर्मणः अविवक्षा कृता। ततः कृतपदस्य पूर्वपदेन साकं समासे इनि प्रत्यये कृतपूर्वीति रूपं निष्पन्नम्। तदनन्तरं कटकर्मणो विवक्षायाम् अनुक्ते कर्मणि द्वितीया इति कटशब्दात् द्वितीया भवति।